गुरु ईश वंदना, ओम ब्रह्मानंदम परम सुखदम केवलम ज्ञानमूर्तिम द्वंद्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधि साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि अखण्डानन्दबोधाय शिष्यसन्तापहारिणे सच्चिदानन्दरूपाय तस्मै श्रीगुरवे नमः लक्ष्मीर्मेधाधरा पुष्टिः गौरीतुष्टिः प्रभाधृतिः एताभिः पाहि तनुभिः अष्टाभिर्मां सरस्वती सरस्वत्यै नमो नित्यं भद्रकाल्यै नमो नमः वेदवेदान्तवेदाङ्ग विद्यास्थानेभ्य एव च मातस्त्वदीयपदपङ्कजभक्तियुक्ता ये त्वां भजन्ति निखिलान् परान् विहाय ते निर्जरत्वमिह यान्ति कलेवरेण भुवः निवायुगगनाम्बुविनिर्मितेन व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रज्वालितो ज्ञानमयः प्रदीपः साधनादिपवित्रीकरणम् ॐ पुनातिते परिश्रुतग्वं सोमग्वं सूर्यस्य दुहिता वारेण शश्वततना ॐ पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वाभूतानि जातवेदः पुनीहि मा ॐ यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्म तेन पुनातु मा
ॐ पवमानः सुआद्यनः पवित्रेण विचर्षणिः यः पोता स पुनातु मा ॐ उभाभ्यां देवसवितः पवित्रेण सवेन च मां पुनीहि विश्वतः मङ्गलाचरणम् ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवाग्वंसस्तनूभिः व्यशेमहि देवहितं यदायुः पवित्रीकरणम् ॐ अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरः शुचिः ॐ पुनातु पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु आचमनम् ॐ अमृतोपस्तरणमसि स्वाहा ॐ अमृतापिधानमसि स्वाहा ॐ सत्यं यशः श्रीर्मयि श्रीः श्रयतां स्वाहा शिखावन्दनम् ॐ चिद्रूपिणि महामाये दिव्यतेजः समन्विते तिष्ठ देवि शिखा मध्ये तेजो वृद्धिं कुरुष्व मे प्राणायामः ॐ भुवः भुवः ॐ स्वाहा ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवः स्वाहा ॐ न्यासः ॐ वाङ् मे आशिस्तु मुख को ॐ नसोर्मे प्राणोस्तु नासिका के दोनों छिद्रों को ॐ अक्ष्णोर्मे चक्षुरस्तु दोनों नेत्रों को ॐ कर्णयोर्मे श्रोत्रमस्तु दोनों कानों को ॐ बाहुओर्मे बलमस्तु दोनों भुजाओं को ओम उर्वोर में ओजोस्तु दोनों जंघाओं को ओम अरिष्टानि मेंगानि तनुस्तन्वा में सहसंतु समस्त शरीर पर पृथ्वी पूजनम् ॐ पृथ्वी त्वया धृता लोका देवी
त्वं विष्णुना धृता त्वं च धारय मां देवि पवित्रं कुरु चासनम्। संकल्पः। ओम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य श्रीब्रह्मणो द्वितीये परार्धे श्रीश्वेतवाराहकल्पे वैवस्वतमन्वन्तरे भूर्लोके जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तैकदेशान्तर्गते अमुकक्षेत्रे मासानां मासोत्तमे मासे अमुकमासे अमुकपक्षे अमुकतिथौ अमुकवासरे अमुकगोत्रोत्पन्नः अमुकनामाहं सत्प्रवृत्तिसंवर्धनाय दुष्प्रवृत्तिउन्मूलनाय लोककल्याणाय आत्मकल्याणाय वातावरणपरिष्काराय उज्ज्वलभविष्यकामनापूर्तये च प्रबलपुरुषार्थं करिष्ये अस्मै प्रयोजनाय च कलशादि आवाहित देवता पूजन पूर्वकं अमुक कर्म संपादनार्थं संकल्पं अहं करिष्ये। यज्ञोपवीत धारणम्। ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत् सहजं पुरस्तात् आयुष्यमग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। जीर्णोपवीत विसर्जनम्। ॐ एतावद्दिनपर्यन्तं ब्रह्मत्वं धारितं मया जीर्णत्वात्ते परित्यागो गच्छ सूत्र यथा सुखम्। चन्दनधारणम्। ॐ चन्दनस्य महत्पुण्यम् पवित्रं पापनाशनम् आपदां हरते नित्यं लक्ष्मीस्तिष्ठति सर्वदा। रक्षासूत्रम्। ॐ व्रतेन दीक्षामाप्नोति दीक्षयाप्नोति दक्षिणां दक्षिणा श्रद्धामाप्नोति श्रद्धया सत्यमाप्यते। कलशपूजनम्। ॐ तत्त्वायामि ब्रह्मणा वन्दमानः तदा शास्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोध्युरुषग्वं समान आयुः प्रमोषीः। ॐ मनो ज्योतिर्जुषतामाज्यस्य बृहस्पतिर्यज्ञमिमं तनोत्वरिष्टं यज्ञग्वंसमिमं दधातु विश्वे देवास इह मादयन्तामो प्रतिष्ठ। ॐ वरुणाय नमः आवाहयामि स्थापयामि ध्यायामि गन्धाक्षतं पुष्पाणि धूपं
दीपं नैवेद्यं समर्पयामि। ॐ कलशस्थदेवताभ्यो नमः। कलश प्रार्थना। ॐ कलशस्य मुखे विष्णुः, कण्ठे रुद्रः समाश्रितः, मूले त्वस्य स्थितो ब्रह्मा, मध्ये मातृगणा स्मृताः, कुक्षौ तु सागराः सर्वे, सप्तद्वीपा वसुन्धरा, ऋग्वेदोऽथ यजुर्वेदः, सामवेदो ह्यथर्वणः, अङ्गैश्च सहिताः सर्वे, कलशन्तु समाश्रिताः, अत्र गायत्री सावित्री शांति पुष्टि करी सदा, त्वयि तिष्ठन्ति भूतानि, त्वयि प्राणाः प्रतिष्ठिताः, शिवः स्वयं त्वमेवासि, विष्णुस्त्वं च प्रजापति, आदित्या वसवो रुद्रा, विश्वे देवाः सपैत्रिकाः, त्वयि तिष्ठन्ति सर्वेऽपि यतः कामफलप्रदाः, त्वत्प्रसादादिमं यज्ञं कर्तुमीहे जलोद्भव, सानिध्यं कुरु मे देव, प्रसन्नो भव सर्वदा, प्रसन्नो भव सर्वदा। दीपपूजनम्। ॐ अग्निर्ज्योतिर्ज्योतिराग्निः स्वाहा, सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा, अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा, सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा, ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। देवावाहनम्। ॐ गुरुर्ब्रह्मा गुरुर्विष्णुः, गुरुरेव महेश्वरः, गुरुरेव परब्रह्म, तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरम्, तत्पदं दर्शितं येन, तस्मै श्रीगुरवे नमः। मातृवत् लालयित्री च, पितृवत् मार्गदर्शिका, नमोऽस्तु गुरुसत्तायै श्रद्धा प्रज्ञायुता च या। ॐ श्रीगुरवे नमः। आवाहयामि स्थापयामि ध्यायामि। ॐ आयातु वरदे देवि त्र्यक्षरे ब्रह्मवादिनि, गायत्री
छन्दसां मातः ब्रह्मयोने नमोऽस्तु ते ॐ श्रीगायत्र्यै नमः आवाहयामि स्थापयामि ध्यायामि ततो नमस्कारं करोमि ॐ स्तुता मया वरदा वेदमाता प्रचोदयन्तां पावमानी द्विजानाम् आयुः प्राणं प्रजां पशुं कीर्तिं द्रविणं ब्रह्मवर्चसं मह्यं दत्त्वा व्रजत ब्रह्मलोकम् अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सर्वदा सर्वकार्येषु नास्ति तेषामङ्गलम् येषां हृदिस्थो भगवान् मङ्गलाय तनो हरिः विनायकं गुरुं भानुं ब्रह्मवेषुमहेश्वरान् सरस्वतीं प्रणौम्यादौ शान्तिकार्यार्थसिद्धये मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षो मङ्गलाय तनो हरिः त्वं वै चतुर्मुखो ब्रह्मा सत्यलोकपितामहः आगच्छ मण्डले चास्मिन् मम सर्वार्थसिद्धये शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं वन्दे देवमुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवाहनिनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्।
ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीय मामृतात् दुर्गे स्मृता हरसि भीतिमशेषजन्तुः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह कालिकां तु कलातीतां कल्याणहृदयां शिवां कल्याणजननीं नित्यं कल्याणीं पूजयाम्यहं विष्णुपादाब्जसम्भूते गङ्गे त्रिपथगामिनि धर्मद्रवेति विख्याते पापं मे हर जाह्नवी पुष्करादीनि तीर्थानि गङ्गाद्याः सरितस्तथा आगच्छन्तु पवित्राणि पूजाकाले सदा मम ब्रह्मा मुरारे त्रिपुरान्तकारे भानुः शशिभूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु गौरी पद्मा शची मेधा सावित्री विजया जया देवसेना स्वधा स्वाहा मातरो लोकमातरः धृतिः पुष्टिस्तथा तुष्टिः आत्मनः कुलदेवता गणेशेनाधिका ह्येता वृद्धौ पूज्याश्च षोडश कीर्तिर्लक्ष्मीर्धृतिर्मेधा सिद्धिः प्रज्ञा सरस्वती माङ्गल्येषु प्रपूज्याश्च सप्तैता दिव्यमातरः नागप्रेष्ठसमारूढं शूलहस्तं महाबलं पातालनायकं देवं वास्तुदेवं नमाम्यहम् क्षेत्रपालान् नमस्यामि
सर्वारेष्ट निवारकान् अस्य यागस्य सिद्ध्यर्थम् पूजयाराधितान् मया पूजयाराधितान् मया सर्वदेव नमस्कारः ॐ सिद्धि बुद्धि सहिताय श्रीमन् महागणाधिपतये नमः ॐ लक्ष्मी नारायणाभ्याम् नमः ॐ उमा महेश्वराभ्याम् नमः ॐ वाणी हिरण्यगर्भाभ्याम् नमः ॐ शची पुरन्दराभ्याम् नमः ॐ माता पितृचरणकमलेभ्यो नमः ॐ कुलदेवताभ्यो नमः ॐ इष्टदेवताभ्यो नमः ॐ ग्रामदेवताभ्यो नमः ॐ स्थानदेवताभ्यो नमः ॐ वास्तुदेवताभ्यो नमः ॐ सर्वेभ्यो देवेभ्यो नमः ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः ॐ सर्वेभ्यस्तीर्थेभ्यो नमः ॐ एतत्कर्म प्रधान श्रीगायत्री देव्यै नमः ॐ पुण्यं पुण्याहं दीर्घमायुरस्तु षोडशोपचार पूजनम् ॐ सर्वेभ्यो देवेभ्यो नमः आवाहयामि स्थापयामि आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि यज्ञोपवीतं समर्पयामि गन्धं विलेपयामि अक्षतान् समर्पयामि पुष्पाणि समर्पयामि धूपं आघ्रापयामि दीपं दर्शयामि नैवेद्यं निवेदयामि ताम्बूलपूगीफलानि समर्पयामि दक्षिणां समर्पयामि सर्वाभावे अक्षतां समर्पयामि ततो नमस्कारं करोमि ॐ नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः सहस्रकोटि युगधारिणे नमः स्वस्ति वाचनम् ॐ गणानान्त्वा गणपति गंहवामहे प्रियाणान्त्वा प्रियपति गंहवामहे
निधीनां त्वा निधिपति गंहवामहे वसु मम आहम जानी गर्भधमा त्वम जासि गर्भधम्मा। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ पयः पृथिव्यां पय ओषधीषु पयो दिव्यन्तरिक्षे पयो धाः पयस्वतीः प्रदिशः सन्तु मह्यम्। ॐ विष्णोरराटमसि विष्णोः श्नात्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवो असि वैष्णवमसि विष्णवे त्वा। ॐ अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ द्यौः शान्तिरन्तरिक्षग्वं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वग्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि। ॐ विश्वानि देवसवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। ॐ शान्तिः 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 सर्वारिष्ट सुशान्तिर्भवतु। रक्षाविधानम् ॐ पूर्वे रक्षतु वाराहः आग्नेय्यां गरुडध्वजः दक्षिणे पद्मनाभस्तु नैऋत्यां मधुसूदनः पश्चिमे चैव गोविन्दो वायव्यां तु जनार्दनः उत्तरे श्रीपतिरक्षेत् ईशान्यां हि महेश्वरः ऊर्ध्वं रक्षतु धातावो ह्यधोऽनन्तश्च रक्षतु अनुक्तमपि यत्स्थानं रक्षत्वीशो ममादृधृत् अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारः ते गच्छन्तु शिवाज्ञया अपक्रामन्तु भूतानि
पिशाचाः सर्वतो दिशम् सर्वेषाम विरोधेन यज्ञकर्म समारभे अग्निस्थापनम् ॐ भूर्भुवः स्वर्गौरेव भूम्ना पृथिवीव वारिम्णा तस्यास्ते पृथिवीदेवयजनि पृष्ठेऽग्निमन्नादमन्नाद्यायादधे अग्निम् दूतम् पुरो दधे हव्यवाहमुपब्रुवे देवाम् आसादयादिह ॐ अग्नये नमः आवाहयामि स्थापयामि ध्यायामि गन्धाक्षतम् पुष्पाणि धूपम् दीपम् नैवेद्यम् समर्पयामि गायत्रीस्तवनम् यन्मण्डलम् दीप्तिकरम् विशालम् रत्नाप्रभम् तीव्रमनादिरूपम् दारिद्र्यदुःखक्षयकारणम् च पुनातु माम् तत् सवितुर्वरेण्यम् यन्मण्डलम् देवगणैः सुपूजितम् विप्रैः स्तुतम् मानवमुक्तिकोविदम् तम् देवदेवम् प्रणमामि भर्गम् पुनातु माम् तत् सवितुर्वरेण्यम् यन्मण्डलम् ज्ञानघनम् त्वगम्यम् त्रैलोक्यपूज्यम् त्रिगुणात्मरूपम् समस्ततेजोमयदिव्यरूपम् पुनातु माम् तत् सवितुर्वरेण्यम् अग्निप्रदीपनम् ॐ उद्बोध्य स्वाग्ने प्रतिजाग्रिः त्वमेष्टा पूर्ते सर्वं सृजेथामयं च अस्मिन् सदस्थे अध्युत्तरस्मिन् विश्वे देवायजमानश्च सीदत समिधाधानम् ॐ अयन्त एद्म आत्मा जातवेदस्तेनेध्यस्ववर्धस्व चेद्धवर्धय चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेन अन्नाद्येन समेधया स्वाहा इदम् अग्नये जातवेदसे इदम् न मम ॐ समिधाग्निम् दुवस्यत घृतैर्बोधयता तिथिम् आस्मिन्हव्याजुहोतन स्वाहा इदम् अग्नये इदम् न मम ॐ सुसमिद्धाय शोचिषे घृतम् तीव्रम् जुहोतन अग्नये जातवेदसे स्वाहा
इदम् अग्नये जातवेदसे इदम् न मम। ॐ तं त्वा समेद्भिरङ्गिरो घृतेन वर्धयामसि बृहच्छोचाय वेष्ठ्यस्वाहा। इदम् अग्नये अङ्गिरसे इदम् न मम। जलप्रसेचनम् ॐ अदितेऽनुमन्यस्व इति पूर्वे ॐ अनुमतेऽनुमन्यस्व इति पश्चिमे ॐ सरस्वत्यनुमन्यस्व इति उत्तरे ॐ देवसवितः प्रसुवयाज्ञम् प्रसुवयाज्ञपतिम् भगाय देव्यो गन्धर्वः केतपुः केतम् नः पुनातु वाचस्पतिर्वाचम् नः स्वदतु इति चतुर्दिक्षु। आज्याहुतिः ॐ प्रजापतये स्वाहा। इदम् प्रजापतये इदम् न मम। ॐ इन्द्राय स्वाहा। इदम् इन्द्राय इदम् न मम। ॐ अग्नये स्वाहा। इदम् अग्नये इदम् न मम। ॐ सोमाय स्वाहा। इदम् सोमाय इदम् न मम। ॐ भूः स्वाहा। इदम् अग्नये इदम् न मम। ॐ भुवः स्वाहा। इदम् वायवे इदम् न मम। ॐ स्वाहा स्वाहा। इदम् सूर्याय इदम् न मम। गायत्री मन्त्राहुतिः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदम् गायत्र्यै इदम् न मम। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदम् गायत्र्यै इदम् न मम। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदम् गायत्र्यै इदम् न मम। महामृत्युञ्जय मन्त्राहुतिः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीय मामृतात् स्वाहा। इदम् महामृत्युञ्जयाय इदम् न मम। स्विष्टकृत् होमः
ॐ यदस्य कर्मणोत्यरीरिचं यद्वा न्यूनमिहाकरम् अग्निष्टत् स्विष्टकृद्विद्यात् सर्वं स्विष्टं सुहूतं करोतु मे अग्नये स्विष्टकृते सुहूतहूते सर्वप्रायश्चित्ताहूतीनां कामानां समर्धयित्रे सर्वान्नः कामान् समर्धय स्वाहा इदम् अग्नये स्विष्टकृते इदं न मम पूर्णाहुतिः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ पूर्णादर्विपरापत सुपूर्णा पुनरापत वस्नेव विक्रीणावः इषमूर्जग्वंशतक्रतुस्वाः ॐ सर्वं वै पुनग्वं स्वाहा वसुर्धारा ॐ वसोः पवित्रमसिशतधारम् वसोः पवित्रमसि सहस्रधारम् देवस्त्वा सविता पुनातु वसोः पवित्रेण शतधारेण सोप्वा कामधोक्षः स्वाहा नीराजनम् आरते ब्रह्म वेदांत विदो वदन्ते परं प्रधानं पुरुषं तथान्ये वेशोद्गतेः कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय ॐ यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणाः देवाय तस्मै नमः देवाय तस्मै नमः घृतावघ्राणम् ॐ तनूपा अग्नेशि तन्वं मे पाहि ॐ आयुर्दा अग्नेशि आयुर्मे देहि ॐ वर्चोदा अग्नेशि वर्चो मे देहि ॐ अग्नेयन्मे तन्वा ऊनं तन्म आपृण ॐ मेधां मे देवः सविता आदधातु ॐ मेधां मे देवी सरस्वती आदधातु ॐ मेधां मे अश्विनौ देवावाधत्तां पुष्करस्रजौ भस्मधारणम् ॐ
इत्यायुषं जमदग्ने इति ललाटे ॐ कश्यपस्य त्यायुषं इति ग्रीवायाम् ॐ यद्देवेषु त्यायुषं इति दक्षिणबाहुमूले ॐ तन्नो अस्तु त्यायुषं इति हृदे क्षमा प्रार्थना ॐ आवाहनं न जानामि नैव जानामि पूजनं विसर्जनं न जानामि क्षमस्व परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर यस्य स्मृत्या च नामोक्त्या तपो यज्ञक्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतम् प्रमादात् कुर्वतां कर्म प्रच्यवेताध्वरेषु यत् स्मरणादेव तद्विष्णोः सम्पूर्णं स्यादिति श्रुतिः सम्पूर्णं स्यादिति श्रुतिः साष्टाङ्ग नमस्कारः ॐ नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटि युगधारिणे नमः सहस्रकोटि युगधारिणे नमः शुभकामना ॐ स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् लोकाः समस्ताः सुखिनो भवन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात् श्रद्धां मेधां यशः प्रज्ञां विद्यां पुष्टिं श्रियं बलम् तेज आयुष्यमारोग्यं देहि मे हव्यवाहन देहि मे हव्यवाहन पुष्पाञ्जलिः ॐ यज्ञेन यज्ञमयजन्तदेवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः ॐ मन्त्रपुष्पाञ्जलिं समर्पयामि शान्ति अभिषिञ्चनम्
ॐ द्यौः शान्तिरन्तरिक्षग्वं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वग्वं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि ॐ शान्तिः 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 सर्वारिष्ट सुशान्तिर्भवतु। सूर्यार्घ्यदानम् ॐ सूर्यदेव सहस्रांशो तेजो राशि जगत्पते अनुकंपय मां भक्त्या गृहाणार्घ्यं दिवाकर। ॐ सूर्याय नमः आदित्याय नमः भास्कराय नमः प्रदक्षिणा। ॐ यानि कानि च पापानि ज्ञाता ज्ञातकृतानि च तानि सर्वाणि नश्यन्ति प्रदक्षिणपदे पदे प्रदक्षिणपदे पदे अर्जनम्। ॐ गच्छ त्वं भगवन्नग्ने स्वस्थाने कुण्डमध्यतः हुतमादाय देवेभ्यः शीघ्रं देहि प्रसीद मे। गच्छ गच्छ सुरश्रेष्ठ स्वस्थाने परमेश्वर यत्र ब्रह्मादयो देवा तत्र गच्छ हुताशनम्। यान्तु देवगणाः सर्वे पूजामादाय मां किम् इष्टकाम समृद्ध्यर्थम् पुनरागमनाय च पुनरागमनाय च पुनरागमनाय च। हमारे YouTube चैनल शांति कुंज वीडियो गायत्री परिवार को सब्सक्राइब करें एवं बेल आइकन जरूर दबाएं ताकि गायत्री परिवार की विभिन्न गतिविधियों की जानकारी आपको मिलती रहे।